श्रीवेङ्कटेश्वर अष्टोत्तरशतनामावलि ॐ श्रीवेङ्कटेशाय नमः ॐ श्रीनिवासाय नमः ॐ लक्ष्मीपतये नमः ॐ अनमयाय नमः ॐ अमृतासाय नमः ॐ जगद्वन्द्वाय नमः ॐ गोविन्दाय नमः ॐ शाश्वताय नमः ॐ प्रभवे नमः ॐ शेषाद्रिनिलयाय नमः ॐ देवाय नमः ॐ केशवाय नमः ॐ मधुसूदनाय नमः ॐ अमृताय नमः ॐ माधवाय नमः ॐ कृष्णाय नमः ॐ श्रीहरये नमः ॐ ज्ञानपञ्जराय नमः ॐ श्रीवत्सवक्षसे नमः ॐ सर्वेशाय नमः ॐ गोपालाय नमः ॐ पुरुषोत्तमाय नमः ॐ गोपीश्वराय नमः ॐ परस्मै ज्योतिषे नमः ॐ वैकुण्ठपतये नमः ॐ अव्ययाय नमः ॐ सुदातनवे नमः ॐ यादवेन्द्राय नमः ॐ नित्ययौवनरूपवते नमः ॐ चतुर्वेदात्मकाय नमः ॐ विष्णवे नमः ॐ अच्युताय नमः ॐ पद्मिनीप्रियाय नमः ॐ दरापतये नमः ॐ सुरपते नमः ॐ निर्मलाय नमः ॐ देवपूजिताय नमः ॐ चित्रपूजाय नमः ॐ चक्रदराय नमः ॐ त्रिदामे नमः ॐ त्रिगुणाश्रयाय नमः ॐ निर्विकल्पाय नमः निष्कलङ्काय नमः ॐ निरन्तकाय नमः ॐ निरञ्जनाय नमः ॐ वीराभासाय नमः ॐ नित्यतृप्ताय नमः ॐ निर्गुणाय नमः ॐ निरुपद्रवाय नमः ॐ गदाधराय नमः ॐ स्वा नमः ॐ नन्दकिने नमः ॐ शङ्कदारकाय नमः ॐ अनेकमूर्तये नमः ॐ अव्यक्ताय नमः ॐ कटिहस्ताय नमः ॐ वरप्रदाय नमः ॐ अनेकात्मने नमः ॐ दीनबन्धवे नमः ॐ अर्थलोकाभयप्रदाय नमः ॐ आकाशराजवरदाय नमः ॐ योगिहृत्पद्मन्दिराय नमः ॐ दामोदराय नमः जगत्पलाय नमः ॐ पापाग्नाय नमः ॐ भक्तवच्चलाय नमः ॐ त्रिविक्रमाय नमः ॐ शिंसुमाराय नमः ॐ जटामुकुटशोभिताय नमः ॐ शङ्कमध्योल्लसन्मजु किङ्किण्या डङ्करडङ्काय नमः ॐ नीलमो नीलमेघश्यामतनवे नमः ॐ बिल्वपत्रार्चनप्रियाय नमः ॐ जगत्यापिने नमः ॐ जगत्कर्ते नमः ॐ जगद्याक्षिणे नमः ॐ जगत्पतये नमः ॐ चिन्तितार्थप्रदाय नमः ॐ विष्णवे नमः ॐ दासर्वाहाय नमः ॐ दशरूपवते नमः ॐ देवकीनन्दनाय नमः ॐ सौरवे नमः ॐ हयग्रीवाय नमः ॐ जनार्दनाय नमः ॐ श्रवणतारज्याय नमः ॐ पीताम्बराराय नमः ॐ अनघाय नमः ॐ वनमालिने नमः पद्मनाभाय नमः ॐ मृगयासक्तमानसाय नमः ॐ अश्वरूढाय नमः ॐ खड्गदारिणे नमः ॐ धनार्जनसमुत् नमः ॐ घनसारलसन्मध्यकस्तूरितिलकोज्ज्वलाय नमः ॐ सच्चिदानन्दरूपाय नमः ॐ जगन्मङ्गलदाकाय नमः ॐ यज्ञरूपाय नमः ॐ यज्ञभोक्ते नमः ॐ चिन्मयाय नमः ॐ परमेश्वराय नमः ॐ परमार्थप्रदाकाय नमः ॐ शान्ताय नमः ॐ श्रीमते नमः ॐ दोर्दण्डविक्रमाय स नमः ॐ परत्पराय नमः ॐ परस्मै ब्रह्मणे नमः ॐ विभवे नमः ॐ जगदीश्वराय नमः इति श्री వెంకటేశ్వర అష్టోత్తర శతనామవళి సంపూర్ణ